ॐ श्री गणेशाय नमः। अथ दरिद्रनाशन विष्णुस्तोत्रम्। मार्कण्डेय उवाच। नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनम् जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितम् श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनम् गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेति भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम्। मार्कण्डेय उवाच। नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनम् जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितम् श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनम् गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेति भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम्
आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम्। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि शेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम्। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि शेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं
योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम् मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेति भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम् मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेति भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि
अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत्
समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम् मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतम् प्रलम्ब्य बाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनम् जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितम् श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिम् क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि सेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिम् मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनम् जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितम् श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि सेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम्
यो नारसिंहं वपुरास्तितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम् मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेति भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्तितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम् मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि सेति भगवाननादिकृत्
शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्तितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनम् जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितम् श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्तितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनम् जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितम् श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम्
भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि सेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजम् नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्याद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणम् भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि सेते भगवाननादिकृत् शिरोदवीची कणिकाम्बुनोक्षितम् तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरोर्मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम्।